चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं सिञ्जिनीकृतपन्नगेश्वरम् अच्युतानलसायकम् श्रीप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मदविग्रहम् भस्मदिग्धकलेबरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मत्तवारनमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गशीकरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसकं बगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुदिव्यकलेबरम् श्वेलनीलगलं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजम्बरोगिणामखिलापदमपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् मुक्तिफलप्रदं सकलागसङ्गनिबहरणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्षतां निधिमक्षयं हरिपञ्जरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारुणभूताशन सोमपान्निलकाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूतसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मृत्युपीठं रकण्डु सूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च पठेन्नहि तस्य मृत्युभयं भवेत् पूर्णमायुरर्वतमखिलार्थसम्पदमादरं
चन्द्रशेखर एव तस्य ददाति मुक्तिमात्मतः संसारसर्पदष्टानां जन्तूनाम् अविवेकनां चन्द्रशेखरपादाब्जस्मरणं परमौषधम् रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति कालकण्ठं कलामूर्तिं कालाग्निं कालनाशनम् नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति अनन्तमव्ययं शान्तमक्षमालाधरं हरम् नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति आनन्दं परमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति देवदेवं जगन्नाथं देवेशं वृषध्वजं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति स्वर्गापवर्गदातारां सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति भस्मोद्धूलित सर्वांगं नागाभरणभूषितं नमामि शिरसा देवं किन्नो मृत्युः कर्ष्यति मार्केण्डेय कृतं स्तोत्रं य पठेत् शिव सन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहम् शिवेशान महादेव वासुदेव सदाशिव कल्पार्देहि मे पूर्णं यावदयोर्गताम् शान्ति।